संस्कृत भाषा शिक्षण में आप सबका स्वागत है। पिछले पाठ में हमने द्वितीया विभक्ति का अभ्यास किया। इस पाठ के आरंभ में हम द्वितीया विभक्ति का कुछ और अभ्यास करके आगे बढ़ेंगे। वयम् आरंभे पूर्वतन पाठस्य किंचित स्मरणं कुर्मः। अत्र बहूनि वस्तूनि सन्ति। करदीपः अस्ति। अहं करदीपं स्वीकरोमि। अहम् उपनेत्रं स्वीकरोमि। अहम् उपनेत्रं ददामि। स्वीकरोतु। बहु समीचीनम्। अहं करदीपं ददामि। एवमेव वाक्यं वदामः। अहं पुस्तकं ददामि। अहं धनं ददामि। अहं पत्रं ददामि। तथा वाक्यानि वदामः। इदानीं भवन्तः एकम् एकं वाक्यं वदन्ति वा? किं किं ददति? वदन्तु। अहं फलं ददामि। भवती फलं ददाति? उत्तमम्। अहं वदतु। लेखनीं ददामि। वदतु। अहं लेखनीं ददामि। अहं पत्रं ददामि। उत्तमम्। अहं वस्त्रं ददामि। समीचीनम्। अहं नेत्रं ददामि। नेत्रं ददाति। नेत्रदानं करोति। बहु उत्तमं। समीचीनम्। अहं कंकणं ददामि। कंकणम्। उत्तमम्। अहं फलं ददामि। बहु समीचीनं। कृपया उपनेत्रं ददातु। धन्यवादः। कृपया करदीपं ददातु। धन्यवादः। कृपया ददातु। वयं यदा किमपि प्रार्थनां कुर्मः कृपया ददातु वदामः। किं वाक्यं वदामः? कृपया ददातु। बहु समीचीनं। वयम् इदानीम् एकम् अभ्यासं कुर्मः। मम समीपे बहूनि वस्तूनि सन्ति। अहम् एकम् एकं वस्तु दर्शयामि। उदाहरणं करदीपः। सर्वे कृपया करदीपं ददातु वदन्तु। करदीपः। कृपया करदीपं ददातु। उत्तमम्। दन्तकूर्चः। कृपया दन्तकूर्चं ददातु। चमसः। कृपया चमसं ददातु। कंकतम्। कृपया कंकतं ददातु। संगणकं। संगणकं वदन्तु। कृपया संगणकं ददातु। ध्वनिमुद्रिका। कृपया ध्वनिमुद्रिकां ददातु। सांद्रमुद्रिका। कृपया सांद्रमुद्रिकां ददातु। CD-ROM इत्यर्थे सांद्रमुद्रिका इति वदामः। पुनः वदन्तु। कृपया सांद्रमुद्रिकां ददातु। कर्तरी। कृपया कर्तरीं ददातु। पत्रिका। कृपया पत्रिकां ददातु। लेखनी। कृपया लेखनीं ददातु। जब हम किसी वस्तु को किसी से मांगना चाहते हैं तब हम कहते हैं कृपया ददातु। अभी आपने सीखा कि जिस वस्तु को मांगा जाता है उसकी द्वितीया विभक्ति होती है। अकारांत, आकारांत तथा ईकारांत शब्दों के द्वितीया विभक्ति रूप में अम जोड़ा जाता है। वयम् इदानीम् अन्यमेकम् अभ्यासं कुर्मः। भवतः नाम किम्? मम नाम मयूरः। मयूरः। उत्तमम्। अहम् एकं वाक्यं लिखामि। मयूरः
पठति मयूरः पठति मयूरः किं किं पठति भवन्तः वदन्तु वदन्तु का वदति भवती वदतु मयूरः पत्रिकां पठति उत्तमं मयूरः पद्यं पठति उत्तमं मयूरः समाचारपत्रं पठति उत्तमं मयूरः भगवद्गीतां पठति कः वदति मयूरः पुस्तकं पठति मयूरः वेदं वदति पठति एकक्षणं मयूरः वेदं पठति वदतु मयूरः वाक्यं पठति उत्तमं मयूरः पाठ्यपुस्तकं पठति मयूरः बृहत् वाक्यं पठति समीचीनम् इदानीम् अन्यत् वाक्यं वदामि अहम् अन्नं खादामि अहं फलं खादामि भवन्तः किं किं खादन्ति वदन्ति वा भवती वदतु अहं पायसं खादामि उत्तमम् अहम् आम्रफलं खादामि अहं मोदकं खादामि मोदकम् उत्तमम् अहं चाकलेहं खादामि चाकलेहः वदतु अहं चाकलेहं खादामि उत्तमम् अहम् ऐस्क्रीम् खादामि पयोहिमं वदतु अहं पयोहिमं खादामि बहु समीचीनम् अहं फलं खादामि उत्तमम् जब हमारे घर कोई अतिथि आते हैं तो हम संस्कृत में उनका स्वागत कैसे करते हैं यह आपको प्रत्यक्ष उदाहरण स्वरूप दिखाएंगे भवत्याः नाम किं मम नाम अहल्या अहल्या चिन्तयन्तु अहल्या मम अतिथिः अस्ति सा मम गृहम् आगच्छति अहं कथं तया सह सम्भाषणं करोमि इति भवन्तः शृण्वन्तु आगच्छतु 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 उपविशतु कुशलं वा आं सर्वं कुशलं गृहे सर्वं कुशलम् आं सर्वं कुशलम् अत्रमपि कुशलम् आम् अत्रापि सर्वं कुशलं माता कुशलिनी अस्ति आं कुशलिनी भवत्याः अनुजः विद्यालयं गच्छति आं गच्छति किञ्चित् पानीयं ददामि मास्तु भो सङ्कोचः मास्तु किञ्चित् स्वीकरोतु किञ्चित् किं ददामि पानीयं किमपि चायं ददामि आम् अस्तु स्वीकरोतु उष्णमस्ति सम्यक् अस्ति सम्यक् अस्ति किञ्चित् शर्करा आवश्यकी किमपि न आवश्यकं सावधानं स्वीकरोतु कः विशेषः मम गृहे श्वः पूजा अस्ति ओ भगिनी नास्ति वा सा विद्यालयं गतवती अस्ति आम्। कस्मिन् समये पूजा 9:30 9:30 5:30 5:30 सर्वे आगच्छन्तु आगच्छामः नमस्कारः नमो नमः पुनर्मिलामः पुनर्मिलामः अतिथिः यदा गृहम् आगच्छति कथं सम्भाषणं करणीयम् इति वयम् इदानीं दृष्टवन्तः इदानीम् अन्यम् एकम् अभ्यासं कुर्मः अत्र गणद्वयम् अस्ति एषः गणः अतिथिः एषः गणः गृहस्थः अतिथिः गृहम् आगच्छति तदा किं सम्भाषणं भवति इति अहमेव वदामि द्वयोः सम्भाषणम् अहम् एवं करोमि चेत् एषः गणः वदति एवं करोमि चेत् एषः गणः वदति मम वाक्यं पुनः उच्चारणीयं वदन्ति वा भवन्तः भवत्यः तत्र पश्यन्तु वदन्तु आगच्छतु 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 धन्यवादः उपविशतु उपविशतु कुशलं वा कुशलं वा आं कुशलं कः विशेषः कः विशेषः विशेषः कोऽपि नास्ति गृहे सर्वं कुशलं गृहे सर्वं कुशलम् आं कुशलं पिता कार्यालयं गतवान् पिता कार्यालयं गतवान् आं गतवान् अनुजस्य परीक्षा समाप्ता अनुजस्य परीक्षा समाप्ता आं समाप्ता ओ विस्मृतवान् ओ विस्मृतवान् पानीयं किं स्वीकरोति पानीयं किं स्वीकरोति किमपि मास्तु सङ्कोचः मास्तु सङ्कोचः मास्तु किञ्चित् स्वीकरोतु भोः किञ्चित् स्वीकरोतु भोः किञ्चित् ददातु किं ददामि किं ददामि
फलरसं ददातु अस्तु ददामि अस्तु ददामि अन्यः विशेषः कः कोऽपि नास्ति कोऽपि नास्ति अस्तु अहं गच्छामि किञ्चित् कालं तिष्ठतु किञ्चित् कालं तिष्ठतु न गच्छामि अस्तु धन्यवादः अस्तु धन्यवादः धन्यवादः इदानीम् अन्यम् अभ्यासं कुर्मः आसन्दः आसन्दः अत्र अस्ति आसन्दः मम पुरतः अस्ति उत्पीठिका पृष्ठतः अस्ति आसन्दः पुरतः अस्ति उत्पीठिका पृष्ठतः अस्ति आसन्दः कुत्र अस्ति उत्पीठिका कुत्र अस्ति संगणकं पुरतः अस्ति कूपी पृष्ठतः अस्ति संगणकं कुत्र अस्ति कूपी कुत्र अस्ति भवतः नाम किम् मम नाम हेमंत भवतः नाम किम् मम नाम वरुणः हेमन्तः वरुणस्य पुरतः अस्ति हेमन्तः कुत्र अस्ति भवतः नाम किम् मम नाम दिलीपः दिलीपः वरुणस्य पृष्ठतः अस्ति दिलीपः कुत्र अस्ति भवत्याः नाम किम् मम नाम प्रिया भवत्याः नाम किम् मम नाम मेघा प्रिया मेघायाः पुरतः अस्ति प्रिया मेघायाः पुरतः अस्ति प्रिया कुत्र अस्ति भवत्याः नाम किम् मम नाम अहल्या अहल्या मेघायाः पृष्ठतः अस्ति अहल्या कुत्र अस्ति भवतः नाम किम् मम नाम विजयः विजया विजया पुरतः आगच्छतु न न पृष्ठतः गच्छतु विजयः पृष्ठतः गच्छति विजयः कुत्र गच्छति भवत्याः नाम किम् मम नाम अर्चना भवत्याः नाम किम् मम नाम माधुरी अर्चना पुरतः आगच्छतु माधुरी पृष्ठतः गच्छतु उपविशतु अहं पुरतः उपविशामि ओ भवती पुरतः उपविशति आगच्छतु आगच्छतु भवती पृष्ठतः गच्छतु माधुरी पुरतः उपविशति माधुरी कुत्र उपविशति अर्चना कुत्र उपविशति भवतः नाम किम् मम नाम प्रसन्नः आगच्छतु भवत्याः नाम किम् मम नाम प्रिया प्रिया आगच्छतु प्रसन्नः मम दक्षिणतः अस्ति प्रिया मम वामतः अस्ति प्रसन्नः दक्षिणतः अस्ति प्रिया वामतः अस्ति दक्षिणतः वामतः ज्ञातं गच्छन्तु हेमन्तः कुत्र अस्ति हेमन्तः मम वामतः अस्ति वरुणः कुत्र अस्ति वरुणः मम दक्षिणतः अस्ति दिलीपः कुत्र अस्ति दिलीपः मम वामतः अस्ति अर्चना कुत्र अस्ति अर्चना मम वामतः अस्ति शुभांगी कुत्र अस्ति शुभांगी मम दक्षिणतः अस्ति माधुरी कुत्र अस्ति माधुरी मम वामतः अस्ति बहु समीचीनम् वयम् इदानीम् अन्यम् एकम् अभ्यासं कुर्मः भवन्तः सर्वे
पार्श्वे कः अस्ति इति वदेयुः। प्रसन्न आरम्भं करोतु। दक्षिणतः कः अस्ति? मम दक्षिणतः हेमन्तः अस्ति। हेमन्त वदतु। मम दक्षिणतः मयूरः अस्ति। मम दक्षिणतः माधुर्य अस्ति। मम दक्षिणतः दीप्ति अस्ति। मम दक्षिणतः प्रिया अस्ति। भवती वदतु। मम वामतः शुभङ्गी अस्ति। मम वामतः लक्ष्मी अस्ति। मम वामतः श्रवन्तः अस्ति। मम वामतः वरुणः अस्ति। मम वामतः नवीनः अस्ति। दक्षिणतः मम दक्षिणतः दिलीपः अस्ति। मम दक्षिणतः विजयः अस्ति। मम दक्षिणतः अर्चना अस्ति। मम दक्षिणतः महती अस्ति। मम दक्षिणतः अहल्या अस्ति। आकाशः उपरि अस्ति, भूमिः अधः अस्ति। आकाशः कुत्र अस्ति? आकाशः उपरि अस्ति। भूमिः कुत्र अस्ति? भूमिः अधः अस्ति। स्वर्गः उपरि अस्ति, पातालम् अधः अस्ति। स्वर्गः कुत्र अस्ति? स्वर्गः उपरि अस्ति। पातालं कुत्र अस्ति? पातालम् अधः अस्ति। उपरि अधः। एतद्विषये अन्यम् अभ्यासं कुर्मः इदानीम्। अत्र कानिचित् पुस्तकानि सन्ति। किं पुस्तकं कस्य उपरि अस्ति वयम् इदानीं वदामः। रघुवंशः रामायणस्य उपरि अस्ति। रघुवंशः कुत्र अस्ति? रघुवंशः रामायणस्य उपरि अस्ति। ब्रह्मसूत्रं कुत्र अस्ति? ब्रह्मसूत्रं रघुवंशस्य उपरि अस्ति। महाभारतं कुत्र अस्ति? महाभारतं ब्रह्मसूत्रस्य उपरि अस्ति। ब्रह्मसूत्रं महाभारतस्य अधः अस्ति। ब्रह्मसूत्रं कुत्र अस्ति? ब्रह्मसूत्रं महाभारतस्य अधः अस्ति। रघुवंशः कुत्र अस्ति? रघुवंशः ब्रह्मसूत्रस्य अधः अस्ति। रामायणं कुत्र अस्ति? रामायणं रघुवंशस्य अधः अस्ति। बहु समीचीनम्। इदानीम् अन्यम् एकम् अभ्यासं कुर्मः। वामतः, दक्षिणतः, पुरतः, पृष्ठतः विषये अहं वदामि, अभिनयं करोमि। भवन्तः अपि वदन्तु, अभिनयं कुर्वन्तु। पुरतः, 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 पृष्ठतः, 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 वामतः, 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 दक्षिणतः, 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 उपरि, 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 अधः, अधः, अधः। अहं पाठयामि, अनुसरतु। एवं तिष्ठतु। पुरतः, पुरतः, पृष्ठतः, पृष्ठतः, पुरतः, पुरतः, पृष्ठतः, पृष्ठतः, दक्षिणतः, दक्षिणतः, वामतः, वामतः, दक्षिणतः, दक्षिणतः, वामतः। वामतः। हस्तम् एवं करोतु। एवं। पुरतः, पुरतः, पृष्ठतः, पृष्ठतः, पुरतः, पुरतः, पृष्ठतः, पृष्ठतः, दक्षिणतः, दक्षिणतः, वामतः, वामतः, दक्षिणतः, दक्षिणतः, वामतः। वामतः। पुरतः, पृष्ठतः, वामतः, दक्षिणतः, उपरि, अधः। ये सब दिशा संबंधित अव्यय है। वयम् इदानीम् एकं सुभाषितं शृणुमः। उपकारिषु यः साधुः साधुत्वे तस्य को गुणः अपकारिषु यः साधुः स साधुरिति कीर्तितः उपकारिषु यः साधुः साधुत्वे तस्य को
कीर्तितः वयम् इदानीं यत् सुभाषितं श्रुतवन्तः तस्य अर्थः एवम् अस्ति। लोके केचन जनाः अस्माकम् उपकारं कुर्वन्ति, अन्ये केचन अपकारं कुर्वन्ति। ये उपकारं कुर्वन्ति तेषां विषये सर्वे सन्तुष्टाः भवन्ति, तेषां विषये साधुत्वं दर्शयन्ति एव। किन्तु यः अपकारं करोति तस्य विषये अपि यः साधुत्वं दर्शयति, यः तस्यापि उपकारं करोति सः वस्तुतः साधुः। अन्यथा यः मम उपकारं करोति तस्य अहम् उपकारं करोमि चेत् तत्र साधुत्वं किमपि नास्ति। यः अपकारं करोति तस्यापि यः उपकारं करोति सः वस्तुतः साधुः। हम तो साधारण व्यक्ति हैं, जो हमारा उपकार करते हैं उसके बदले में हम भी उनका उपकार करते हैं। पर दुनिया में कुछ ऐसे भी सज्जन और साधु व्यक्ति हैं जो अपने अपकार करने वाले व्यक्ति का भी उपकार करते हैं। वास्तव में यही महान व्यक्ति की महानता है। एकः ग्रामः अस्ति। ग्रामे एकः धनिकः अस्ति। सः महान् धनिकः। तस्य सुन्दरं भवनम् अस्ति, पत्नी अस्ति, पुत्राः सन्ति, गृहे सेवकाः सन्ति, कृषिभूमिः अस्ति, सर्वमपि अस्ति। तस्य कापि न्यूनता नास्ति। अतः सः सर्वदा उपविशति, तथा सः धनिकः तिष्ठति। परन्तु आश्चर्यं नाम तस्य समीपे सर्वमपि अस्ति, किन्तु सः धनिकः निद्रां न प्राप्नोति। रात्रौ निद्रामेव कर्तुं सः न शक्नोति। एकदा सः स्वगृहे उपविष्टवान् आसीत्, चिन्तनं कुर्वन् आसीत्। तस्मिन्नपि दिने तस्य निद्रा न आगता। किमर्थं मम एवं भवति इति तस्य मनसि महती चिन्ता उत्पन्ना। तस्मिन्नेव समये दूरतः सः एकं गीतं शृणोति। मधुरं गीतम् आसीत्। कः एवं गायति इति सः न जानाति। तथापि पश्यामि इति चिन्तयित्वा सः गीतस्य ध्वनिम् अनुसरन् अग्रे अग्रे गच्छति। तस्य गृहतः समीपे एव एकं कुटीरं पश्यति सः। तस्मिन् कुटीरे कश्चन निर्धनः आसीत्। सः तत्र शयनं कृतवान् आसीत्। शयनं कृत्वा भित्तिम् आलम्ब्य शयनं कृत्वा उच्चैः गायन् आसीत्। सन्तोषेण सः गायति। तस्य मुखे सन्तोषः दृश्यते। तद्दृष्ट्वा धनिकस्य आश्चर्यं भवति। अतः सः प्रश्नं पृच्छति, भोः मित्र, भवान् एतावता आनन्देन गायन् अस्ति, भवतः आनन्दस्य किं कारणम् इति पृच्छति। तदा सः निर्धनः उत्तरं वदति, महाशय, मम समीपे धनं किमपि नास्ति। सत्यं, तद् अहं जानामि। किन्तु अहं बहिः पश्यामि, प्रकृतिं पश्यामि। इदानीं प्रकृतिः कथं शोभते। वसन्तकालः अस्ति। सर्वत्र पुष्पाणि विकसन्ति। भ्रमराः सञ्चारं कुर्वन्ति। वसन्तकालस्य सौन्दर्यं सर्वत्र दृश्यते। एतद् अस्ति, अहं तद् पश्यामि।
भवान् वस्तुतः किं करोति? मम समीपे तत् नास्ति, एतत् नास्ति, अन्यत् नास्ति, तदेव चिन्तनं करोति। यद्यपि भवतः समीपे बहु बहु अस्ति, तथापि भवान् यत् नास्ति तस्य विषये चिन्तनं करोति, अतः दुःखम् अनुभवति। अहं यत् अस्ति तस्य विषये चिन्तनं करोमि, अतः अहं सुखम् अनुभवामि। एतदेव रहस्यम् इति निर्धनः वदति। तस्य वचनं श्रुत्वा धनिकस्य ज्ञानोदयः भवति। सत्यमेव खलु, वयं सर्वदापि यद् अस्ति तस्य विषये चिन्तनं कुर्मः चेत् सन्तोषम् अनुभवामः। यत् नास्ति तस्य विषये एव चिन्तनं कुर्मः चेत् वयमपि दुःखम् अनुभवामः। कथायाः अर्थः ज्ञातः? धन्यवादः। नमो नमः। Thank you.